सर्वेभ्यो नमः। धनतेरसावसरे सर्वेषां मम शुभाशयाः। सिंहपुरसंस्कृतभारत्याः 2021 दीपावली उत्सवे प्रथमदिनस्य कार्यक्रमे सर्वेषां हार्दिकस्वागतम्। इदानीं प्रार्थना। गायिका कुमारी रुक्मिणी। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानं हात्हुतं मन्ये वन्दे संस्कृतमातरम्। धन्यवादः सहोदर्या। मम नाम लक्षणा। अहं सिंहपुरसंस्कृतभारत्याः छात्रा। कार्यक्रमस्य प्रथम अंशम् इस्कान् भजनम्। हरेर् नाम हरेर्नामेव केवलं कलौ नास्त्येव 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 गतिरन्यथा. In this age of Kali Yuga, there is no other way other than the chanting of the holy name Hare Krishna Mahamantra. And there is no other way, and there is no other way, and there is no other way. Let us sing Hare Krishna Mahamantra together. Jai Jai Radha Ramana Hari Om. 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 Jai Jai Radha Ramana Hari
एकः विशेषसन्देशः श्री सुनील आचार्य ओदितुम् आमन्त्रयामि। आचार्यस्य परिचयं दातुं देवनाथन् महोदयम् आमन्त्रयामि। नमस्कारः। सिंहपुर संस्कृतभारत्याः अद्यतन दीपावली महोत्सव कार्यक्रमे विशेषभाषणकर्ता मान्यः श्री सुनील आचार्यः महाशयः द्वैतवेदान्ते PhD प्राप्तवान्। मैनस्क्रिप्टालजी NLP एंड तंत्र सारंग प्रवरे PG डिप्लोमा प्राप्तवान् अस्ति। महोदयः अनेके राष्ट्रस्तरीय पुरस्काराः प्राप्तवान्। ऑल इंडिया संस्कृत श्लोक अंताक्षरी स्पर्धायां 1998 तमे वर्षे गोल्ड मेडल, मंत्रालय राघवेंद्र स्वामी मठस्य धीरश्री प्रशस्ति, इस होलिनेस श्री विश्वेश तीर्थ स्वामितः शतसहस्र प्रवर इति पुरस्कारः, बेंगलुरु 4th चैप्टर द्वारा बेस्ट टीचर इति पुरस्कारः प्राप्तवान् अस्ति। इदानीं महोदयः बेंगलुरु नगरे महाविद्यालये संस्कृत विभागस्य प्रमुखः अस्ति, प्राध्यापकः अपि अस्ति। अद्य महोदयः दीपावली उत्सवाचरण विषये विशेष भाषणं साधयितुम् अत्र आगच्छन् अस्ति। इदानीम् अहं सुनील आचार्य महोदयं निवेदयामि, अस्मान् बोधयतु इति। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वकादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। भवति यदनुभावादेडमुकोऽपि वाग्मी जडमतिरपि जन्तुर्जायते प्राज्ञमौलिः। सकलवचनचेतो देवता भारती सा मम वचसि निधत्तां सन्निधिं मानसे च। आचार्यः पवनोऽस्माकम् आचार्याणि च भारती, देवो नारायणश्रीशः देवी मङ्गलदेवता। आपादमौलिपर्यन्तं गुरूणाम् आकृतिं स्मरेत्, तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। तपस्वाध्याय शुश्रूषा कृष्णपूजारतं मुनिं विश्वेशमिष्टदं वन्दे परिव्राट् चक्रवर्तिनं। श्रीगुरुभ्यो नमः, परमगुरुभ्यो नमः, श्रीमदानन्दतीर्थ भगवत्पादाचार्यगुरुभ्यो नमः। हरिः ओम्। समेषां संस्कृतानुरागिणां तथा संस्कृतभाषया भाषाविषये ये च तत्र प्रयत्नं कुर्वन्तः सन्ति तेषां कृते साभिमानेन सप्रेम्णा च अहम् अभिनन्दनानि प्रत्यर्प्य संस्कृतभारती देशविदेशेषु संस्कृतभाषायाः प्रसरणे तथा संस्कृतभाषाविषये ये च स्व आसक्तिं प्रकटयन्ति तेषाम् उद्धरणार्थं तथा संस्कृतगत विचारान् सर्वत्र प्रसरणार्थं सदा कटिबद्धा अस्ति इति सर्वेपि तत्र भवन्तः सन्तः जानन्ति एव। संस्कृत संभाषण आंदोलनेन संस्कृतस्य पुनः वैभव संपादनाय तद्वारा देशस्य अस्य
पुनरपि जगद्गुरुत्वप्रापणाय क्रियमाणान् नैकविधान् प्रयत्नान् भवन्तः सर्वेपि जानन्ति एव। लक्ष्यस्य एतस्य सिद्धिः महत् तपः अपेक्षते इति पुनर्न वक्तव्यम्, किन्तु अस्मत्पूर्वजैः सञ्चितं तपः न अल्पम्। तस्य फलस्वरूपेण प्रयत्न अपेक्षया अपि अधिकप्रमाणेन शीघ्रं च वयं फलं प्राप्नुवन्तः स्मः। बहवः जनाः इदानीं नित्यव्यवहारे संस्कृतस्य उपयोगं कुर्वन्ति। मातृभाषारूपेण अपि संस्कृतेन वदतां बालानां संख्या दिने दिने वर्धमाना अस्ति। अनेकेषु विद्यालयेषु संस्कृतस्य संस्कृतमाध्यमेन एव पाठनम् आरब्धमस्ति। शताधिकाः सहस्राधिकाः युवती युवकाः देशस्य नानाभागेषु संस्कृतार्थमेव कार्यं कुर्वन्तः सन्ति। विदेशेष्वपि निवसन्तः भारतीयाः अपि संस्कृतविषये आकृष्टाः भवन्तः सन्ति इत्येतत् सर्वमपि सर्वेषाम् अपि अस्माकं मोदाय एव। परन्तु अभिलषितस्य लक्ष्यस्य सुदूरस्थितित्वात् यदि अस्माकं कार्यस्य वेगः न वर्धेत तर्हि तत्प्राप्तौ अपि विलम्बः भविष्यत्येव। तदनिच्छन्तः वयं सर्वेपि संस्कृतानुरागिणः, संस्कृतविषये ये च पाण्डित्यम् अधिगताः, वयं सर्वेपि सर्वप्रयत्नेनापि कार्यस्य गतिं वर्धयेम। सिंहपुरी अर्थात् सिंगपुर मध्ये संस्कृत भारती अथवा संस्कृत भारत्याः प्रचारकाः प्रसारकाः गीर्वाण भाषायाः अथवा संस्कृत प्रेमिणः ये च सन्ति तेषां कृते आदौ सप्रेम्णा साभिमानेन च कार्तिक मासाधिपति कार्तिक दामोदरस्य पूर्णानुग्रहम् अहं तत्रादौ सम्प्रार्थ्य दीपावली पर्वणः अंगत्वेन दीपावली विषये कथं दीपावली देशेषु विदेशेष्वपि जनाः समाचरन्ति, कथं दीपावली पर्वणः अर्थं वयं चिन्तयामः इत्यस्मिन् विषये शास्त्राधारित विषयान् यत्किञ्चित् वाक्शुद्ध्यर्थं भवद्भिः सह अहं कलापपुरस्सरेण तत्र विषयप्रस्तावनं भवतां पुरतः कर्तुम् अहं यते। पश्यन्तु, वर्षाकालः यावत् क्षीणतां प्राप्नुयात् तावता पर्वाचरणस्य आरम्भः भवति। इदानीं सर्वत्र अस्माभिः व्यासजयन्ती अथवा गुरुपूर्णिमा, श्रावणपूर्णिमा, गणेशचतुर्थी, नवरात्रोत्सवः इत्येवं विधानि नानाविध पर्वाणि उपस्थितानि भवन्ति।
महापर्वाणि यथा तथैव लघुपर्वाणि अपि भवन्त्येव बहूनि। कानिचन पर्वाणि विविधेषु राज्येषु विभिन्नैः प्रकारैः विविध संप्रदाय अनुसारेण आचर्यन्ते। पुनः कानिचन तु केषुचित् राज्य विदेशेष्वपि अथवा राज्यविशेषेष्वपि अथवा तत्तत् संप्रदायानुसारेण तस्मिन् राज्ये विभिन्नतया आचर्यन्ते। एतादृश आचरणं केवलं भारते अथवा भारतीयैः एव एतादृशरीत्या आचरणं कर्तुं साध्यं भवति, नान्यत्र न अन्येषु जनेषु इति तु सत्यपूतः विषयः। भारतीये जीवने तु एतादृशानां पर्वणाम् आचरणस्य विशेषमहत्त्वं भवति। अद्य कालप्रभावतः पर्व आचरणे पूर्ववत् श्रद्धा भक्ति उत्साहादयः महता प्रमाणेन न दृश्येरन् चेदपि पर्व आचरण प्रवृत्तिः न सर्वत्र अपगता इति तु अत्र विशेषविचारः। प्रायः एतादृशेषु विषयेषु काल अनुगुणं परिवर्तनम् अंगीकरणीयं भवति इति भासते। पर्व आचरणम् आनंद अनुभवाय यथा तथैव तत्त्वस्मारणाय अपि भवति इत्येतत् न विस्मर्तव्यम् अस्माभिः। वस्तुतः पर्वव्याजेन आनन्दम् अनुभूय तत्त्वं यदि उपेक्ष्येत, पुनरेकवारम् अहं वदामि, यदि पर्वव्याजेन आनन्दम् अनुभूय तत्त्वं यदि उपेक्ष्येत तर्हि पर्व आचरणादिकं व्यर्थमेव स्यात्। तत्त्वानां संस्मरणात् तेषाम् अनुष्ठानात् च एव पर्व आचरणस्य सार्थकता। तदेव पश्यन्तु, संस्कृतभाषायां शब्दः पदम् इति तत्र प्रभेदं पश्यामः। दुरदृष्टवशात् आङ्ग्लभाषायां शब्दस्य तथा पदस्यापि वर्ड इति शब्देनैव तत्र व्यवहारः क्रियते। सुप्तिङन्तं पदम् इति सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति महावैयाकरणाः महर्षि पाणिनिः तत्र पदस्य निर्वचनं कृतवन्तः। परन्तु यदि तत् अत्र विशेषस्तावत् पदे शब्दः भवति, परन्तु शब्दे पदस्य प्रस्तुतिः नास्ति। यदा सुप्रत्ययस्य वा तिङ्प्रत्ययस्य शब्दस्य वा धातोः सह योजनं भवति, तत्र पदेन वा
अर्थात सुबन्तं तिङन्तं च पदसंज्ञं स्यादिति प्रत्ययस्य शब्देन साकं वा धातुना सह मेलनं यदा प्रत्ययस्य भवति तदा पदम् इति पदस्य व्यवहारः युज्येत। किमर्थम् एतदुक्तम् इति चेत् तत्त्वानां संस्मरणात् तेषाम् अनुष्ठानात् च पर्वाचरणस्य सार्थकता इति मया उक्तम्। यदि केवलं यन्त्ररूपेण अस्माभिः कार्यादिकं क्रियते चेत् तर्हि अस्माकं कर्मणः सार्थक्यं न भवत्येव। सर्वदा अस्माभिः अर्थं बुद्ध्वा एव शब्दस्य रचना इति तत्र व्याकरणे नियमः वर्तते। अर्थं बुद्ध्वा शब्दरचना। विना शब्दार्थः, विना शब्दस्य अर्थात शब्दस्य अर्थम् अविदित्वा यदि शब्दप्रयोगः क्रियते चेत् तर्हि केवलं स शब्दः दुन्दुभिनाद इव इति प्राज्ञैः तत्र उक्तम्। दुन्दुभिः अर्थात् ड्रम इति कथ्यते खलु, तथा रीत्या न भवेत्। अतः पर्वाचरणसमये पर्वस्य अर्थं विदित्वा, क्षम्यतां, पर्वणः अर्थं विदित्वा तदनन्तरं यदि पर्वणः आचरणम् अस्माभिः क्रियते चेत् तदा एव अस्माकम् आचरणस्य सार्थक्यं भवति इति प्राज्ञाः कथयन्ति। अर्थकेन्द्रितचिन्तनप्राबल्यात् स्वसुख एकचिन्तनप्राधान्यात् तथा समाजहितपरिगणन न्यूनाच्च महत् नैतिक मूल्य अधःपतनं परिलक्ष्यते अद्यत्व सर्वत्र। पश्यन्तु, गृहे यदि प्राज्ञाः भवन्ति चेत् ते सर्वदा गृहे कथयन्ति एतदाचरणं करोतु, एतत् मा करोतु इति। परन्तु कनिष्ठाः ते सर्वेपि पुरतः ते ज्येष्ठान् न तिरस्कुर्वन्ति, परन्तु आधुनिक पाश्चात्य विचारे मग्नाः अथवा पाश्चात्य संस्कृतिं तत्र अनुसरणे निमग्नाः आधुनिकजनाः अस्माकं प्राचीन भारतीय पद्धतिं ये च ज्येष्ठाः गृहे निवसन्ति ते यदा अस्मान् प्रति स्मारयन्ति तदा कनिष्ठाः किं कथयन्ति गृहे? तद आचरणे अहं न उत्सुकः अथवा नोत्सुका। किमर्थम् आचरणीयम्? आचरणे किं प्राप्यते? आचरणस्य अर्थः कः? यदि मया एवं रीत्या आचरणं क्रियते चेत् किं लभ्यते मत्कृते? एतादृशरीत्या नानाविध प्रश्नमालिकाम् एव कनिष्ठाः ज्येष्ठान् मालिकया प्रश्नमालिकया अलङ्कुर्वन्ति। परन्तु यदा ज्येष्ठाः
तेषां प्रश्नानाम् उत्तरं दातुं प्रयत्नं कुर्वन्ति तदा कनिष्ठाः उत्तरं श्रोतुं ते मनः न कुर्वन्ति। अतः अर्थकेन्द्रितविषयचिन्तनप्राबल्यात् अस्माभिः सदा अस्माकं प्राचीनपद्धतिं प्राचीनपरम्परां सर्वदा अस्माभिः गौरवं प्रदर्श्येदेव। उत्सवाचरणं वस्तुतस्तु अतीव सरलं। पूजादिकं कृत्वा विशेषपाकादिकं सज्जीकृत्य बन्धुमित्रादिभिः सह भूरि भोजनं कृतं चेत् उत्सवाचरणं समाप्तम् इव इति आधुनिकाः भावयन्ति। किन्तु पश्यन्तु, उत्सवाचरणम् अतिसरलं, परन्तु तत्त्वाचरणं तथा न सुकरम्। आचरणे तत्त्वस्य आनयनाय महदेव मनोबलम् अत्यावश्यकम्। निरन्तरं प्रयासः आवश्यकः। बद्धश्रद्धता अपि च तत्र आवश्यकी। तत्त्वम् अनुसरणीयम् इति यावत् संकल्पः क्रियेत तावता लालसा आलस्यादयः अस्मान् आक्रमन्ति। तस्मात् संकल्पमात्रेण एव सर्वं परिसमाप्यते बहूनां जीवने। परन्तु संकल्प एव इदानीं लुप्ताः भवन्ति। वस्तुतः तत्त्वम् आचरणकाले कष्टदायकमेव, किन्तु परिणामे तु तत् हितावहं भवति। भोजनसुखादयस्तु दर्शनमात्रेण एव मोहं जनयन्ति खलु। सुचारुतया अस्मत्पुरतः तिष्ठन्तः अस्मान् विमोहयन्ति भोजनादिकं। तस्मादेव न ज्ञायते यत् तत्त्व आचरणरूपस्य संकल्पस्य शैथिल्यं कथं कदा जायेत इति। तत्त्वाचरणविषयः यदा उपस्थितः भवेत् तदा तद्विषये बद्ध आधराः केचन स्मर्यन्ते सहजतया। तेषु अन्यतमः प्रातस्मरणीयः भगवान् वेदव्यासः। भगवता व्यासेन ब्रह्मसूत्रद्वारा पुराणरचनाद्वारा अस्मान् प्रति परम अनुग्रहं कृतवन्तः सन्ति। अतः भारतीयाः वयं ये च भारते निवसन्ति तथा अन्यदेशेष्वपि निवसन्तः सन्ति, ते सर्वेपि व्यासमहर्षिणा निर्मितं शास्त्रं यदस्ति शास्त्रस्य चिन्तने तथा शास्त्रार्थ अवगमनेन यदि अर्थं बुद्ध्वा कर्मणि प्रवृत्तिम् अस्माभिः प्रदर्श्यते चेत् नूनं कर्मणः फलं वयं निश्चयेन अनुभवामः। एतत् मनसि स्थिररूपेण अवबुद्ध्य दीपावली पर्वणः तदंगत्वेन दीपावली पर्वणः विषयम् अधिकृत्य तत्र भवतां संस्कृत अभिमानिनाम् उद्दिश्य यत्किञ्चित् अहं वच्मि। पश्यन्तु, अस्माकं भारतवर्षे बहूनि पर्वाणि
उत्सवाश्च सन्ति। अन्यान्यमतीयानां यावन्तः उत्सवाः ततोप्यधिकाः सन्ति अस्माकं हिन्दू धर्मे, अथवा हिन्दुधर्मीयाः अनेक उत्सवान् अधिकतया वैभवेन ते समाचरन्ति। तेषां व्यवस्थिताध्ययनेन बहवः अंशाः ज्ञाताः भवन्ति। दीपावली पर्व प्राचीनतमं पर्व इति परिगणितं। वस्तुतः तत्सम्बद्धाः नैके पौराणिककथाः श्रूयन्ते, अनेके ऐतिहासिकशोधाः च प्रवृत्ताः दृश्यन्ते। यथा वयं जानीमः, श्रीकृष्णः नरकासुरं संहृतवान् यत् तस्य स्मरणार्थं नरकचतुर्दशी आचर्यते इति। प्रतिपत्तिथौ विष्णुः वामनः भूत्वा बलिं सेवितवान् इति च पौराणिककथां वयं जानीमः एव। दीपावली कथं कदा आरब्धा इत्यादीन् विषयान् अधिकृत्य ऐतिहासिकदृष्ट्या शोधकार्यम् आधिक्येन प्रवर्तेत। पौराणिककथाः श्रद्धादृष्ट्या महत्वोपेताः। ऐतिहासिकशोधकार्यं तु वैज्ञानिकदृष्ट्या विशेषमहत्वं प्राप्नोति। सर्वाणि पर्वाणि समाजे विशेषप्रभावं जनयन्त्येव। सामान्येषु दिनेषु स्वकार्यादिषु आसक्ताः जनाः विशेषदिने धार्मिकसांस्कृतिकादीन् उत्सवान् आचरन्तः महता आनन्दम् अनुभवन्ति, आनन्दं प्राप्नुवन्ति च। अतः उत्सवाः समाजस्य सुव्यवस्थितायै आवश्यकाः। चारित्रिकविषयसङ्ग्रहेण देशस्य प्राचीनसंस्कृतेः परिचयः अपि तत्र तत्र लभ्यते। अनेन परिचयेन किं लभ्यते इति प्रश्नस्य उत्तरं तावत् अयञ्च परिचयः देशाभिमानं वर्धयति। अत्र घटनाम् एकां स्मारयितुम् अहम् इच्छामि। 1690 वर्षे ऋग्वेदी नामकः कश्चन मराठी लेखकः आर्याच्या समाचा इतिहास इत्येतस्मिन् ग्रन्थे भारतीयपर्वणां चारित्रिक इतिवृत्तं विवृणोति। एतस्मिन् ग्रन्थे सर्वेषां पर्वाणाम् आचरणविधानादयः विस्तृतेन वर्णिताः दृश्यन्ते। पर्वाणि विविधप्रकारकाणि, कानिचन ऋतुसम्बद्धानि भवन्ति, यथा दीपावली, संक्रमणं, युगादिः इत्यादि। पुनः कानिचन चारित्रिकघटनासम्बद्धानि भवन्ति, यथा गान्धी जयन्ती, शिवाजी जयन्ती, श्रीरामनवमी इत्येवमादीनि। शैव वैष्णवादि धार्मिकरूपाणि पर्वाणि अपि च बहूनि सन्ति। तानि तत्सिद्धान्तश्रद्धावद्भिः भक्त्या श्रद्धया च आचर्यन्ते। दीपावली तु सार्वजनीनां सार्वत्रिका च। शैव वैष्णव शाक्त जैन बौद्ध मतभेदाः ये च सन्ति, सर्वमतावलम्बिनः अपि एतत् उत्सवम् आचरन्ति श्रद्धया भक्त्या च। अत एव एतस्य उत्सवस्य सार्वजनिकमहत्वम् अधिकं वर्तते। एतस्य पर्वणः आचरणं कदा आरब्धम् इत्यत्र पूर्णस्पष्टता नास्त्येव। उज्जयिनी राजः विक्रमादित्यः इति प्रथितः उज्जयिन्याः राजः
उज्जयिन्याः राजा एतस्मिन् दिने एव पट्टाभिषिक्तः जातः इत्यतः तस्मात् विक्रमशकस्य आरम्भः जातः। ततः पूर्वम् एव दीपावलीपर्वणः आचरणम् आसीत् इति संशोधनतः ज्ञायते। संशोधनक्षेत्रे अद्यापि विदेशीयानाम् एव पात्रं महत्त्वभूतं दृश्यते। मार्गरेट् स्टीवन्सन् नामिका इंग्लैंड देशीया काचित् महिला राइट्स ऑफ द ट्वाइस बॉर्न अर्थात ब्राह्मणानाम् आधिकारिकं कर्म इत्यस्मिन् विषये ग्रन्थम् एकं लिखितवती। एतस्मिन् ग्रन्थे अन्यपर्वणाम् इव दीपावलीपर्वणः आचरणादि विषयाः विस्तृतेन विवृताः दृश्यन्ते। तेषु केचन आयन् अक्बरी नामके ग्रन्थे लिखितमस्ति यत् अक्बर चक्रवर्ती दीपावली पर्व आचरणे भागं वहति स्म इति। 16 क्रिस्ताब्दे विजयनगरस्य राजानः इदं पर्व वैभवेन आचरन्ति स्म इति च श्रूयते। अपि च मराठा प्रदेशे अर्थात् महाराष्ट्र मध्ये 10मे क्रिस्ताब्दे एव एतस्याः आचरणं प्रचलति स्म इति ज्ञायते। कश्मीरदेशे तु 7म शताब्द्याः प्रागेव दीपावली आचरणपरम्परा दृश्यते स्म इति च अवगच्छाम। अपि च सुप्रसिद्धः नाटककारः श्रीहर्षः राजा च श्रीहर्षः स्वीये नागानन्द नाटके 4थे अंके अहमपि महाराज विश्वावसुना समादिष्टः यथा सुनन्द अस्मिन् दीपप्रतिपदुत्सवे मलयवत्याः जामातुश्च एतदुत्सवानुरूपं यत्किञ्चित् प्रदीयते इत्युक्त्वा प्रतिहारी निर्गच्छति। पश्यन्तु अत्र दीपप्रतिपदुत्सवे इति नागानन्दनाटककारः श्रीहर्षः यश्च 6ठ शताब्देः उत्तरार्धे देशम् इमं समीचीनतया तत्र परिपालितवान्, तस्य राज्ञः नागानन्दनाटके दीपावलीपर्वणः उल्लेखं वर्तते। अर्थात् 6ष्ठे अथवा 7मे अब्दे अथवा 7मे शताब्दे दीपावलीपर्वणः उल्लेखम् अत्र पश्यामः। राजा हर्षवर्धनः 7मशतकीयः यस्मिन् सभायां बाणभट्टप्रभृतयः श्रेष्ठाः विद्वांसः आसन्, स एव श्रीहर्षवर्धनः। तस्य नाटके दीपावलीपर्वणः उल्लेखं वर्तते। अपि च सोमदेवसूरिणः यशस्तिलकचम्पू इति महाकाव्ये अपि दीपावलीवर्णनं कृतं दृश्यते। एवं चारित्रिक आधारतः निर्णेतुं शक्यते यत् 5मशतकात् प्रागेव एषः उत्सवः व्यवहारे आसीत् इति। वैज्ञानिकदृष्ट्या अपि दीपावल्याः महत्त्वं किञ्चित् चिन्तयामः। पर्वणाम् आचरणं मानवस्य बौद्धिके मानसिके च विकासे विशेषपरिणामं जनयति। पौराणिकं चारित्रिकं मुखं यावत् चिन्त्यते तावत् न चिन्त्यते वैज्ञानिकमुखविषये। दीपावली शरत्कालस्य मध्यभागे सम्भवति, सत्यं खलु? शरत्कालस्य आरम्भे नवरात्रमहोत्सवः प्रचलति। तावता वर्षाकालः समाप्तः भवति। अर्थात् कृष्यां भूमौ बीजानि उक्तानि सन्ति। यदि सुवृष्टिः स्यात् तर्हि तानि बीजानि सम्यक् प्ररूढानि स्युः। रोगादिबाधा यदि न स्यात् तर्हि सस्यानां वर्धनं समीचीनं स्यात्। अत एव शरत्काल आरम्भे नवरात्रमहोत्सवकाले महालक्ष्मी काली महादुर्गारूपेण शक्तिदेवताम् आराधयन्ति सर्वत्र जनाः। अतः नवरात्रोत्सवः नाम पूजापर्व इति यदि वयं वदामः तर्हि न तत्र अतिशयोक्तिः। अस्माकं भारतवर्षं तावत् कृषिप्रधानम्
अतः अत्रत्याः सर्वे व्यवहाराः कृषिव्यवहार अनुगुण्येन एव प्रवर्तन्ते प्रायः। वर्षाकाले कृषिबलाः सर्वे प्राधान्येन कृषिकार्ये निमग्नाः भवन्ति। अतः तत्काले उत्सवाः पर्वाणि च न्यूनानि। शरत्काले कृषिकाः अल्पं विरामं प्राप्नुवन्ति। इतः पूर्वं कृतानां कर्मणां फलप्राप्तिकालः भवति किञ्चिदग्रे। हेमन्तकाले तु धान्यानि पक्वतां यान्ति। अतः तत्काले धान्यसस्यकर्तन, शोषण, आनयन, स्वच्छीकरण, संग्रहादि कार्येषु कृषिवलाः मग्नाः भविष्यन्ति। दीपावलीसमये एव तेषां कश्चन विरामः। केषां कृषिवलानां दीपावलीसमये एव तेषां विरामः। अतः एतं कालं ते सम्भ्रमेण उत्सवाद्याचरणपुरस्सरं यापयितुम् इच्छन्ति। अतः दीपावली मनोरञ्जकपर्व इति वक्तुं शक्नुमः वयम्। अत एव दीपावली पर्व आचरण अंगतया पूजा, पुरोहितानां मन्त्रतन्त्रादयः वा अत्यल्पाः भवन्ति। एतस्य आचरणे जातिभेदादयः बाधकाः न भवन्त्येव। कैश्चित् दीपावली अर्धनवरात्रोत्सवः इत्यपि निर्दिश्यते। नवरात्रोत्सवस्तु विजयदशमीम् अपि अविहाय 10 दिनपर्यन्तं प्रचलति। दीपावली 5 दिनात्मिका। अतः सा नवरात्रोत्सवस्य अर्धभागायिता खलु। 5 दिनात्मकस्य एतस्य पर्वणः अंगतया प्रथमे दिने एव रंगवल्ली सुगन्धद्रव्यादिभिः गृहम् अलङ्क्रियते सर्वत्र। एतस्मिन् ततः पूर्वं गृहं शुद्धीकृत्य चूर्णवर्णैः सर्वत्र सुशोभितं क्रियते। एतस्मिन्नेव काले आकाशः निरभ्रः सन्निर्मलतया सुन्दरतया च दृश्यते। अतः वर्णादिभिः कृताः अलङ्काराः शोभन्ते, दीर्घकालं तिष्ठन्ति च। वर्षाधारया प्रक्षालितं भवेत् इति वायुवेगः सौन्दर्यं नाशयेत् इति वा भीतिः न भवति एतस्मिन् काले। अत एव उत्सवव्याजेन गृहालङ्करणं विहितम्। प्रथमं दिनं जलपूर्णपर्वत्वेनापि प्रसिद्धम्। द्वितीये दिने यत् अभ्यञ्जनम् अर्थात् विशेषस्नानं करणीयं, तदर्थं जलसंग्रहः क्रियते प्रथमे दिने। आधुनिके एतस्मिन् काले एतत् अत्यावश्यकं कर्म। अन्यथा अभ्यञ्जनकाले एव जलस्य स्थगनात् अव्यवस्था भवेत्। नरकचतुर्दशी दिने अर्थात् द्वितीय दिने सूर्योदयात् पूर्वम् एव सर्वे जागरिताः भवन्ति। उषःकाले जागरणेन मनसि आह्लादः प्रादुर्भवति। शीघ्रं शयनं शीघ्रं जागरणं च आरोग्याय भवति खलु। अभ्यञ्जनम् एतस्य दिनस्य विशेषः। आरोग्यशास्त्रे अभ्यञ्जनस्य विशेषमहत्त्वं वर्तते। विशेषमहत्त्वं वर्णितं। तैलसम्मर्दनेन चर्मगताः स्नायुगताः च केचन व्याधयः अपगताः भवन्ति। अत एव प्रकृतिचिकित्सायां तैलोद्वर्तनस्य विशेषमहत्त्वं परिकल्प्यते। स्वस्थे शरीरे एव स्वस्थं मनः भवितुं वर्धयन्ति। अतः अभ्यञ्जनादयः पर्वणः शोभां वर्धयन्ति। विशिष्य भारतीयपर्वाणि सर्वाणि अभ्यञ्जनादेव आरभ्यन्ते, यत्तदपि एतस्मादेव कारणात्। तदनन्तरं किं? तदनन्तरं गृहपूजा भवति। सर्वाणि द्वाराणि चूतपत्रैः, कार्पासहारैः अथवा विविध पुष्पैः अलङ्क्रियते। आश्रयदातुः गृहस्य विषये कृतज्ञताप्रकाशनस्य कश्चन क्रमः अयम्।
दीपावलीनिमित्तं बन्धुबान्धवाः समागच्छन्ति। विशेषतः जामातारः श्वशुरगृहम् आगच्छन्ति। तत्रापि प्रथमदीपावल्यवसरे श्वशुरगृहगमनं रोचकम् अनुभवं भवति। बान्धवानां गमनागमनेन उत्सवस्य शोभा तु वर्धति। तेनैव सह परस्परकथनात् दुःखस्य तनूभवनं सुखस्य वर्धनं च सम्भवति। सर्वाणि पर्वाणि स्वादुभक्ष्याणां कारणतः अतिशयशोभां प्राप्नुवन्ति। पर्वभेदतः भक्ष्येषु अपि वैविध्यं सम्भवति सर्वत्र। तच्च वैविध्यं काल अनुगुणेन। रामनवमी पर्व ग्रीष्मकाले भवति, अतः तस्मिन् पर्वणि पानकवितरणाय सर्वत्र प्राधान्यं पश्यामः। मकरसङ्क्रमणकाले शीतकालयोग्यानां तिलानां वितरणं सेवनं च। शिशिरकाले शरीरात् शैत्यांशनाशः भवति। तिलस्य स्नेहांशात् च स नाशः तनुतां याति। ततः युगादिपर्वदिने गुडमिश्रितं निम्बकदलं सेव्यते। सुखदुःखे समरूपेण गृहीतव्य इत्येतं सन्देशं दिशति एतत्। एवमेव दीपावलीसमये मधुरभक्ष्याणां प्राधान्यम्। आगमिष्यतः समृद्धफलोदयस्य कामनया सन्तोषेण सेव्यन्ते भक्ष्याणि सर्वत्र। अमायां लक्ष्मीपूजा क्रियते। जैनमतीयाः वणिजः च एतद्दिनं प्राधान्येन आचरन्ति। आराधनं तु अनौपचारिकपद्धत्या एव। पुरोहितादीनां पात्रम् अत्र अत्यल्पम्। अत्र विशिष्य एकः विचारः मया प्रस्तूयते। पश्यन्तु, केवलं लक्ष्म्याः पूजनं यदि युष्माभिः क्रियते चेत् निश्चयेन लक्ष्म्याः अनुग्रहः न प्राप्नुवन्ति। ये च केवलं लक्ष्म्याः पूजनं कुर्वन्ति ते लक्ष्म्याः कृपायाः पात्रस्य भूतं न भवति, पात्रभूतं न भवन्ति ते, परन्तु अपात्रीभूताः भवन्ति। यतोहि शास्त्रे एवं निर्दिष्टं वर्तते। लक्ष्मी सहित नारायणस्य पूजा एव यदा क्रियते तदैव लक्ष्मी परिपूर्णतया स्वभर्तुः आदेशं स्वीकृत्य साक्षात् लक्ष्मी अपि अनुग्रहं करोति। यदि लक्ष्म्याः पतिं परमात्मानं तिरस्कृत्य केवलं लक्ष्म्याः पूजनं यदि क्रियते चेत् लक्ष्म्याः अवकृपा एव भवति। शास्त्रेषु एवं निर्दिष्टं वर्तते, लक्ष्म्याः अनुग्रहः न भवति, अलक्ष्म्याः अनुग्रहः एव तत्र भवति। दीपावली नाम आवली इति शब्दस्य समूहः इति, अर्थात् दीपानाम् उत्सवः दीपावली। शरत्काले निर्मलः भवति आकाशः, वायुश्च मन्दं मन्दं वाति। अतः तैलदीपः अपि गृहात् बहिः एव स्थापयितुं शक्यः। अन्यस्मिन् काले एवं रीत्या बहिः दीपस्य स्थापनं कर्तुं न शक्नुमः। अत एव दीपानां चित्ताकर्षिका व्यवस्था केवलम् एतस्मिन् पर्वणि दृश्यते। अद्यतनकाले विद्युद्दीपानाम् उपयोगः क्रियमाणः दृश्यते, तथापि न ते तैलदीपसमाः। तैलदीपानां मन्दः प्रकाशः, दीपशिखायाः चाञ्चल्यं, दीपानाम् आवलीनां रम्यता च अवर्णनीयां शोभां कल्पयेत्। पुण्यक्षेत्रेषु जलस्य उपरि दीपाः प्लाव्यन्ते। तद्दृश्यं तु अद्यापि वयं पश्यामः। दीपावली पर्वणः समये
विशिष्य गंगायाम् एवमेव सरयूनद्याम् उत्तरप्रदेशे सर्वत्रापि तत्र या च नद्यः सन्ति नद्याम् अस्मिन् पर्वणि भक्तजनाः तत्र जलस्य उपरि दीपान् ते प्लावयन्ति। तद्दृश्यं तु नितरां नयनमनोहरम्। दीपावल्याः अपरः प्रमुखः विशेषः नाम स्फोटकानाम् आस्फोटनम्। जनाः एतत् आमोदेन पश्यन्ति। विविध आकाराणि स्फोटकानि आकाशे भूमौ च विविधरूपाणि दर्शयन्ति, जनान् रञ्जयन्ति च। शरदः निर्मलाकाशः, अमायाः ज्योत्स्नारहिताः रात्रिः च तेषां ज्वालनाय समुचितः कालः। अत एव एतत् पर्व बालेभ्यः विशेषतः रोचते। विदेशेष्वपि एषः उत्सवः आचर्यते अन्यदेशीयैः, अन्यदेशवासिभिः, भारतीयैः च अपि। पश्यन्तु, बलिप्रतिपदि महाविष्णुः वामनरूपेण बलिं त्रिपादपरिमितां भूमिं याचित्वा त्रिविक्रमरूपेण पदद्वयनिरपेक्षेण भूम्याकाशो अभिव्याप्य तृतीयं पदं बलेः शिरसि एव निधाय बलिं पातालम् अगमयत् इति पौराणिकी कथा श्रूयते। एतस्मिन् दिने बलिः स्वस्य राज्यं द्रष्टुं सायंकाले आगच्छति इति जनानां विश्वासः। अत एव कलशदर्पणादिसहितं मण्डपं निर्माय गोपालकृष्णसमेतस्य बलिचक्रवर्तिनः पूजा क्रियते, विशिष्य एतस्मिन् दिने। तदा अपि स्फोटकानि आस्फोट्यन्ते। आस्फोटकानां शब्दः कर्णौ बधिरीकरोति, वायुमालिन्यं च वर्धयति इति स्फोटक आस्फोटनं निषिध्यते अद्य। किन्तु पूर्वं तु वृक्षाः बाहुल्येन आसन्, ते वायुं शुद्धीकुर्वन्ति स्म। वत्सरे एकवारं तेषां ज्वालनं हानिकारकं न भवति स्म। अधुना तु जनानां संख्या प्रवृद्धा, वृक्षाणां संख्या क्षीणा जाता, अतः पर्यावरणं मलिनं भवति इति तु अंगीकरणीयम् एव। स्फोटकानां मुख्यः उद्देशः युद्धोपयोगिता। पूर्वं राजानः शरत्काले नूतनानां स्फोटकवस्तूनाम् उत्पादनं कुर्वन्ति स्म। वायौ आर्द्रता यदा न्यूना भवति स एव तेषां निर्माणार्थं योग्यः कालः। अतः तैः तेषां निर्माणार्थं शरत्कालः एव चितः। पूर्वतनवर्षीयाणि यानि अवशिष्यन्ते स्म तानि विनोदार्थम् उपयुज्यन्ते स्म। एतेन पुरातनानाम् उपयोगः, नूतनानां च सङ्ग्रहश्च भवति। स्फोटकानाम् आस्फोटनतः अपरः लाभः अपि प्राप्यते स्म। तेषां स्फोटनं यदा क्रियते तदा तेषु स्थितः गन्धकांशः वायुमण्डलं प्रविशति। गन्धकं कीटनिवारकम्। इदानीं तु अनेकानि कीटनिवारक औषधानि उपलभ्यन्ते इत्यतः तेषाम् उपयोगः अल्पः इति भासेत। पूर्वं तु रासायनिक औषधानां परिचयः, उपयोगः वा अल्पः एव आसीत्। तदा एतत् कृत्यं कीटनिवारक उपयोगी अपि भवति स्म। तत्रापि शरत्काले धान्यानां पक्वताकाले कीटबाधा अधिका, अतः स्फोटकानाम् आस्फोटनं लाभकारकम् एव आसीत्। दीपज्वालनं स्वेच्छया सञ्चरतां सर्पादि विषजन्तूनां गृहस्य प्रवेशनं निवारयति। अपि च दीपावली पर्वकाले गोपूजा अपि प्रचलति।
एतस्मिन् काले पुष्पाणि आधिक्येन न प्राप्यन्ते, अतः एव वर्षाकाले पुष्पपूजनव्रतानि बहूनि। किन्तु शरत्काले गोपूजनादयः सामान्याः पूजाः। मधुरभक्ष्यसेवनस्य पृष्ठभूमौ अपि वैज्ञानिकी दृष्टिः अस्ति एव। प्रतिदिनं सामान्यं भोजनं प्रचलत्येव, कादाचित्कतया भूरि भोजनं मनसः देहस्य च उल्लासाय एव स्यात्। भूरि भोजनं यथा तथैव उपवासः अपि कादाचित्कतया स्यादेव। अत एव केषुचित् पर्वसु निराहारतया स्थितिः विहिता। पश्यन्तु, ह्यः अस्माभिः अर्थात् आश्वयुज शुक्लपौर्णम्यां कोजागरपौर्णमी इत्यपि अपरं नाम वर्तते पूर्णिमायाः। तस्मिन् दिने आदिनं मध्यरात्रिपर्यन्तं निराहारतया पूजा पारायणादिकं कृत्वा नारायणसहितलक्ष्म्याः पूजनम् अवश्यम् अस्माभिः कर्तव्यमेव इति शास्त्रादेशः। अतः केषुचित् पर्वसु निराहारतया स्थितिः विहिता। पक्षे एकवारम् एकादश्यां तिथौ निराहारतया स्थितिः आरोग्यदृष्ट्या लाभकरी एव। पंचमे दिने भ्रातरः भगिनी गृहं गत्वा भोजनं कुर्वन्ति। तद्दिनं यमद्वितीया इति उच्यते। भ्रातृभगिन्योः समागमः विशेष आनन्दाय स्यादेव। भ्रात्रा दत्तम् अल्पमपि उपायनं बहुमूल्यकं मन्यन्ते भगिन्यः। एवम् अस्मत्पूर्वजाः अल्पीयसा एव व्ययेन अधिकम् आनन्दं लाभं च प्राप्नुवन्ति स्म। विशिष्य हिन्दूनां बहूनि पर्वाणि सन्ति यत् तद्भूषणाय एव न तु दूषणाय। निरन्तरकार्यकारणतः यन्त्रमपि दूषितं भवति। एवं स्थिते का कथा दूषितं, का कथा मानवानाम्? अतः कार्याणां मध्ये मनोविनोदस्यापि योजनं निश्चयेन प्रशस्यते। अतः वयं सर्वे सबान्धवाः आनन्देन दीपावलीम् आचरामः इत्युक्त्वा सर्वत्र दीपावली पर्वाचरणं कर्तुं समुत्सुकाः ये च जनाः सन्ति तेषां कृते साभिमानेन सप्रेम्णा च पुनरप्येकवारम् अहम् अभिनन्दनानि प्रत्यर्प्य संस्कृतभारतीद्वारा सिंहपुरी मध्ये ये च तत्र संस्कृतभाषायाम् अध्ययने आसक्तिम् अपि च अस्माकं संस्कृत्याः विषये शोधादिकं च कर्तुं निमग्नाः सन्ति तेषां कृते साभिमानेन सप्रेम्णा च अहम् अभिनन्दनानि प्रत्यर्प्य भवन्तः सर्वेपि संस्कृत भाषा प्रसरणे अस्माकं संस्कृत्याः उन्नतिं च सर्वत्र प्रसरणार्थं कटिबद्धाः भवेयुः इति प्रेम्णा आग्रहम् अपि कृत्वा दीपावली पर्वणः शुभाशयम् अपि तत्र भवतां सज्जनानां कृते सप्रेम्णा अहम् अभिनन्दनानि वचोद्वारा निर्दिश्य मम व्यापारं विरमामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।
यदवोचमहं तेन प्रीयतां कमलालयः। अपि च न विस्मरेयुः दीपावलीपर्वणः अस्मिन् शुभ अवसरे भवन्तः सर्वेपि गृहं पुरतः अभितः सर्वत्रापि दीपप्रज्वालनं कृत्वा जगति अंधकारः अज्ञानरूपेण यथा सर्वत्र प्रसृतः तादृशम् अंधकारं निवारयितुं भगवतः प्रसादं सर्वैः तत्र अवश्यं प्रार्थनीयम् इति पुनरपि आग्रहपूर्वकेन अहं सर्वान् सम्प्रार्थ्य मम वाक् व्यापारात् विरमामि। यदवोचमहं तेन प्रीयतां कमलालयः। धन्यवादाः। सर्वं श्रीकृष्णार्पणमस्तु। ज्ञानोत्पादक अस्ति खलु। धन्यवादसन्देशं दातुं देवनाथन् महोदय आगच्छति। अस्माकं भाग्यमेव यत् महाशयः सुनील आचार्यः अद्य अस्माकं कृते दीपावलिपर्वण समाचरणविषये बोधनं कृतवान्। पर्वण आचरस्य सार्थकत्वं किं, तस्य तत्व अर्थः कः, पर्वणं कथम् आचरणीयम् अस्माभिः इति बहूनां विषयाणां विवरणं बहु स्पष्टतया सरलतया च यथा वयं सुलभतया अवगन्तुं शक्नुमः तथा उत्तमरीत्या श्रावितवान्। संस्कृतभारत्याः सिंहपुरसंस्कृतभारत्याः पक्षे अत्र विद्यमानानां सर्वेषां पक्षे अपि श्री सुनील आचार्य महोदयं सादर प्रणाम कृत्वा धन्यवादं समर्पयामि। बहवः धन्यवादाः महाशय। संस्कृत बान्धवाः सर्वेषां मम दीपावली शुभाशयाः। धन्यवादः महोदय। इदानीम् ऐक्यमन्त्रं गातुम् आगच्छति कुमारी रुक्मिणी। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः सोदर्य। अद्यतनकार्यक्रमस्य समापनं भवति। पुनः श्वः सायङ्काले 8:15 मिलामः। धन्यवादः।